ओम श्री गणेशाय नमः। श्री लक्ष्मी नारायण स्तोत्र। सत्यव्रत क्षेत्र ललाम भूतो बाहासरित्तिर विराजमानः। मखी प्रकृष्टो यर्षाणि पाले नारायणो यत विभाति लक्ष्म्याम्। आत्रेय गोत्राम्बुधि पूर्ण चंद्रे आचारशीले रभितो वरिष्ठे। आशास्यमानः परभक्ति युक्ते नारायणो भाति सहेव लक्ष्म्या। श्री वैष्णवाग्रे सरमाननीया आचार्यवर्या जगति प्रसिद्धः। सतसंप्रदाया वनबद्ध दीक्षा त्वया प्रदाता जगतां विभान्ति। भाग्यं जगत्यामुपवर्णनीयं त्वदीय सेवा फलमामनन्ति। अस्तोक दिव्या ध्वरवेदि भोग्ये जाने ग्रहारे तव भाग्यमेतत्। इष्टार्थ सिद्धै भवतोपदिष्ट मिष्ट्यादिकं भूरि कृतं हि यत्र। यज्ञो हि नारायणनाम रूपः त्वमत्र भासीति विभावये त्वाम्। आत्रेय गोत्रे कजनी प्रकृष्टः द्विजा द्विजत्वं प्रतिपद्यमानः। भूयस्तरां विष्णुपदे चरन्तः विभान्ति तुष्टस्त्वमिहासि भूत्यै। नारायणत्वं रमया समेतः प्राचीं दिशं वीक्ष्य मुहुः प्रसन्नः। कुतो न जाने परमं रहस्यं यूपोज्ज्वलं स्तम्भमवेक्ष्यसे किम्। यज्ञस्य साक्षी स्थिर एव लोके यज्ञस्थली चापि विभाति सुस्था। ततोऽभिजाता वसतो ग्रहारः विश्वप्रसिद्धोऽप्यधुना त्वयैव। काञ्चोत्तराचोत्तमतां प्रणीता यज्ञैर्हि सज्जः किल यायजूके। अत्र्यन्ववायान्वयद्विद्वदग्रे सुस्वध्वरेरध्वरद्वेदिदीप्रे। श्रीवादिहंसाम्बुधिसूर्यवर्य वंशावतंसेः किल विप्रवर्यः। श्री श्रीनिवासा ध्वरिविप्रतिष्ठां प्राप्तो ग्रहारो यर्षाणि पाले। प्रतिष्ठितस्त्वं निजभूम्नि नित्यं प्रतिष्ठितस्त्वं परमाग्रहारे। पुनः प्रतिष्ठा भवतः प्रशस्या चिराय नारायण सन्निधस्त्वं। यमापयं प्राह्वयत स्म हृष्टो वरप्रदो वारणशैलमूर्ध्नि। देवाधिराजो प्ययदीक्षितोऽसौ कूटस्थ एवा भवदत्रिगोत्रे। कल्याणकुल्या कमनीययूपः कार्श्यं कुतः प्राप न वेद्मि तत्त्वम्। क्षमस्व सर्वानपराधवर्गान् हृद्ये समीक्ष्य स्वसुधा कटाक्षात्। कल्याणकुल्यां मृतवाहिनीशात् यूपः समुच्छाम्यमुपेतु भूयः। त्वदीयधामो ज्वलतामुपेयात् आराधनं ते नवतां प्रदद्यात्। काञ्ची घटाम्बीत्यभिधानभाजः श्रीवेङ्कटाचार्यमुखः कवीन्द्राः। यत्सन्निधानात् अतुलां प्रतिष्ठां
संप्राप्य नारायण संविभासी दभ्रेतरे धाम निवर्धमानो दभ्रं परम धाम समाश्रितोऽसि अदभ्रदृष्ट्या स्वयमेधमानः भद्राणि नारायण संविधेयः विधि प्रणीते सुभगेष्वमेधे समुद्भवन श्यामल हव्यवाहः अस्तोकभोग्या ध्वरहव्यभोक्ता नयत्यहोतान् स्वपुरं स्मदेवः कलिः प्रदुष्टः कवयोऽपि नष्टः कल्याणकुल्याप्यमृतेन हीनां जाताश्च दूरे सुखजीविकायै परन्तु नारायण सुस्थिरोऽसि पूतोग्रहारो मखजालकृत्या पूतास्थली सत्पदरेणुपूर्णां पूता वयं ग्राम सुनाम धृत्या वसेम नारायण ते कटाक्षे श्री सूक्त होमेन कृतेन भक्त्या ग्राम समृद्धिं सकलामुपैतु देव समारा धन संप्रहृष्टः अभीष्टदायी सततं विभातु अत्र्यन्ववाये जनिमेत्य सेवा रतेन मावासरगोत्तमेन भक्त्या कृतं स्तोत्रमिदं पठन्तः लक्ष्मीकटाक्षेण विभान्तु लोके लक्ष्मीनारायणं देवं मन्दिरं नूतननिर्मितं रक्षितां यागशालां च दृष्ट्वा तुष्टिं भजेमहि श्री सत्यनारायणाष्टक आदिदेवं जगत्कारणं श्रीधरं लोकनाथं विभुं व्यापकं शङ्करं सर्वभक्तेष्टदं मुक्तिदं माधवं सत्यनारायणं विष्णुमीशं भजे सर्वदा लोककल्याणपारायणं देवगोविप्ररक्षार्थ सद्विग्रहं दीनहीनात्मभक्ताश्रयं सुन्दरं सत्यनारायणं विष्णुमीशं भजे दक्षिणे यस्य गंगा शुभा शोभते राजते सा रमा यस्य वामे सदा यः प्रसन्नाननो भाति भव्यश्च तं सत्यनारायणं विष्णुमीशं भजे संकटे संगरेयं जनः सर्वदा स्वात्मभीनाशनाय स्मरेत् पीडितः पूर्णकृत्यो भवेत् यत् प्रसादाच्च तं सत्यनारायणं विष्णुमीशं भजे वाञ्छितं दुर्लभं यो ददाति प्रभु साधवे स्वात्मभक्ताय भक्तिप्रियः सर्वभूताश्रयं तं हि विश्वंभरं सत्यनारायणं विष्णुमीशं भजे ब्राह्मणः साधुवैश्यश्च तुङ्गध्वजो ये भवन विस्तृता यस्य भक्त्यामरा लीलया यस्य विश्वं ततं तं विभुं सत्यनारायणं विष्णुमीशं भजे येन चाब्रह्म बाल तृणं धार्यते सृज्यते पाल्यते सर्वमेतज्जगत् भक्तभावप्रियं श्रीदयासागरं सत्यनारायणं विष्णुमीशं भजे सर्वकामप्रदं सर्वदा सत्प्रियं वन्दितं देववृन्दैर्मुनीन्द्रार्चितं पुत्रपौत्रादि सर्वेष्टदं शाश्वतं सत्यनारायणं विष्णुमीशं भजे अष्टकं सत्यदेवस्य भक्त्या नरः भावयुक्तोऽस्मुदा यस्त्रिसन्ध्यं पठेत् तस्य नश्यन्ति पापानि तेनाग्निनाम् इन्धनानीव शुष्काणि सर्वाणि वै श्रीचन्द्रस्तोत्र श्वेताम्बरान्वितवपुरवरशुभ्रवर्णं श्वेताश्वयुक्तरथगं सुरसेविताङ्घ्रिं दोर्भ्यां वृताभयगदं वरदं सुधांशुं
श्रीवत्समौक्तिकधरं प्रणमामि चन्द्रम् आग्नेयभागे सरथो दशाश्वस् चात्रेयजो यामुनदेशजश्च प्रत्यङ्मुखस्थश्चतुरस्रपीठे गदाधराङ्गो वररोहिणीशः चन्द्रं चतुर्भुजं देवं केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणं चन्द्रं च द्विभुजं गेयं श्वेतवस्त्रधरं विभुं श्वेतमाल्याम्बरधरं श्वेतगन्धानुलेपनं श्वेतछत्रधरं देवं सर्वाभरणभूषणम् एतत् स्तोत्रं तु पठतां सर्वसम्पत्करं शुभं शयापस्मारकुष्ठादि तापज्वरनिवारणम् इदं निशाकरस्तोत्रं यः पठेत् सततं नरः सोपद्रवाद् विमुच्येत नात्र कार्या विचारणा। अथ श्रीगुरुस्तोत्रम् शास्त्रान्तरेऽपि यत् प्रोक्तं चरेच्छास्त्रानुसारतः महतां समयश्चापि प्रमाणं वेदसंहितम् अथ स्तोत्रं प्रवक्ष्यामि गुरोः स्वात्मस्वरूपिणः येन भक्तिपथे दिव्यः प्रसिद्ध्यते परात्मनि यः श्रीपुराणपुरुषस्य मुखारविन्दात् सम्भूतभक्तिपथमाविरभूत् प्रणेतुं साक्षात्करोति सकलां सकलात्मलीलां तं श्रीमदार्यचरणं शरणं भजेम। यस्याङ्घ्रिपङ्कजयुगेऽम्बुजवज्रचाप कौमोदकी व्रततितोरणशतपताकाः मीनाङ्कुशध्वजयवासि सरोजकुम्भास् तं श्रीमदार्यचरणं शरणं भजेम। यः शारदेन्दुधवलां विमलाब्जगर्भ वासो विशोभिततमां निजभूषणाङ्गीं स्वात्मेन्दिरात् हरिपदां दधते मृतेभ्येस् तं श्रीमदार्यचरणं शरणं भजेम। यश्चक्रशङ्खसुगदाम्बुजभूषिताङ्गो यो यज्ञसूत्रकलितो ललितोर्ध्वपाण्डुः पीताम्बरस्तुलसिकाभरणेत्युदार तं श्रीमदार्यचरणं शरणं भजेम। वर्णाश्रमश्रमकृतैर्विविधैः स्वधर्मैर्दानैर्व्रतैरपि मखैः सुतपो विरुग्रेः नाशीर्भजन्ति चरणाम्बुजमस्य हित्वा तं श्रीमदार्यचरणं शरणं भजेम। दीनस्य हीनसकलागमसाधनस्य पीनस्य पापपटलैरपि लीनबुद्धेः यस्याङ्घ्रधीनमनसः स्वयमेति भक्तिः तं श्रीमदार्यचरणं शरणं भजेम। यः श्वाश्रितोद्धृतिकृते चकमेऽवतारान् तीर्थात्मनायुपदिदे शशुभक्तिमार्गान् सद्यः स्वयं हरिरमुस्य वशीकृतश्च तं श्रीमदार्यचरणं शरणं भजेम। निःसाधनाय चरणाम्बुजमाश्रिताय सम्यग्विशोध्य कुरुते हरिसाञ्जनाय यस्मात् परो न करुणा वरुणालयोऽन्यस् तं श्रीमदार्यचरणं शरणं भजेम। सत्यव्रतक्षेत्रललामभूतो बाहासरित्तेर्विराजमानः
मखी प्रकृष्टो यर्षाणि पाले नारायणो यत विभाति लक्ष्म्याम् आत्रेय गोत्राम्बुधिपूर्णचन्द्रे आचारशीले रभितो वरिष्ठे आशास्यमानः परभक्तियुक्ते नारायणो भाति सहेव लक्ष्म्याम् श्रीवैष्णवाग्रे सरमाननीयाः आचार्यवर्या जगति प्रसिद्धः सतसम्प्रदाया वनबद्धदीक्षा त्वया प्रदाता जगतां विभान्ति भाग्यं जगत्यामुपवर्णनीयं त्वदीयसेवा फलमामनन्ति अस्तोकदिव्या ध्वरवेदि भोग्ये जाने ग्रहारे तव भाग्यमेतत् इष्टार्थसिद्धै भवतोपदिष्टमिष्ट्यादिकं भूरि कृतं हि यत्र यज्ञो हि नारायणनामरूपः त्वमत्र भासीति विभावये त्वाम् आत्रेयगोत्रे कजनी प्रकृष्टः द्विजत्वं प्रतिपद्यमानः भूयस्तरां विष्णुपदे चरन्तः विभान्ति तुष्टस्त्वमिहासि भूत्यै नारायणत्वं रमया समेतः प्राचीं दिशं वीक्ष्य मुहुः प्रसन्नः कुतो न जाने परमं रहस्यं योपोज्ज्वलं स्तम्भमवेक्ष्यसे किं यज्ञस्य साक्षी स्थिर एव लोके यज्ञस्थली चापि विभाति सुस्था ततोऽभिजाता वसतो ग्रहारः विश्वप्रसिद्धोऽप्यधुना त्वयैव काञ्चोत्तराचोत्तमतां प्रणीता यज्ञैर्हि सज्जः किल यायजूके अत्र्यन्ववायान्वयद्विद्वदग्रे सुस्वध्वरेरध्वरद्वेदिदीप्रे श्रीवादिहंसाम्बुधिसूर्यवर्य वंशावतंसेः किल विप्रवर्यः श्रीश्रीनिवासा ध्वरिविप्रतिष्ठां प्राप्तोऽग्रहारो यर्षाणिपाले प्रतिष्ठितस्त्वं निजभूम्नि नित्यं प्रतिष्ठितस्त्वं परमाग्रहारे पुनः प्रतिष्ठा भवतः प्रशस्या चिराय नारायण सन्निधस्त्वं यमापयं प्राह्वयत स्म हृष्टो वरप्रदो वारणशैलमूर्ध्नि देवाधिराजो प्ययदीक्षितोऽसौ कूटस्थ एवा भवदत्रिगोत्रे कल्याणकुल्या कमनीययूपः कार्श्यं कुतः प्राप न वेद्मि तत्त्वं क्षमस्व सर्वानपराधवर्गान् हृद्ये समीक्ष्य स्वसुधा कटाक्षात् कल्याणकुल्यां मृतवाहिनीशात् यूपः समुच्छाम्यमुपेतु भूयः त्वदीयधामो ज्वलतामुपेयात् आराधनं ते नवतां प्रदद्यात् काञ्ची घटाम्बीत्यभिधानभाजः श्रीवेङ्कटाचार्यमुखः कवीन्द्राः यत्सन्निधानात् अतुलां प्रतिष्ठां सम्प्राप्य नारायण संविभासि दभ्रेतरे धाम निवर्धमानो दभ्रं परमधाम समाश्रितोऽसि अदभ्रदृष्ट्या स्वयमेधमानः
भद्राणि नारायण संविधेयः विधि प्रणीते सुभगेष्वमेधे समुद्भवन श्यामल हव्यवाहः अस्तोकभोग्या ध्वरहव्यभोक्ता नयत्यहोतान् स्वपुरं स्म देवः कलिः प्रदुष्टः कवयोऽपि नष्टः कल्याणकुल्याप्यमृतेन हीनां जाताश्च दूरे सुखजीविकायै परन्तु नारायण सुस्थिरोऽसि पूतोऽग्रहारो मखजालकृत्या पूतास्थली सत्पदरेणुपूर्णां पूता वयं ग्राम सुनाम धृत्या वसेम नारायण ते कटाक्षे श्री सूक्त होमेन कृतेन भक्त्या ग्राम समृद्धिं सकलामुपैतु देव समारा धन संप्रहृष्टः अभीष्टदायी सततं विभातु अत्र्यन्ववाये जनिमेत्य सेवा रतेन मावासरगोत्तमेन भक्त्या कृतं स्तोत्रमिदं पठन्तः लक्ष्मीकटाक्षेण विभान्तु लोके लक्ष्मीनारायणं देवं मन्दिरं नूतननिर्मितं रक्षितां यागशालां च दृष्ट्वा तुष्टिं भजेमहि। श्री सत्यनारायणाष्टक आदिदेवं जगत्कारणं श्रीधरं लोकनाथं विभुं व्यापकं शङ्करं सर्वभक्तेष्टदं मुक्तिदं माधवं सत्यनारायणं विष्णुमीशं भजे सर्वदा लोककल्याणपारायणं देवगोविप्ररक्षार्थ सद्विग्रहं दीनहीनात्मभक्ताश्रयं सुन्दरं सत्यनारायणं विष्णुमीशं भजे दक्षिणे यस्य गंगा शुभा शोभते राजते सा रमा यस्य वामे सदा यः प्रसन्नाननो भाति भव्यश्च तं सत्यनारायणं विष्णुमीशं भजे संकटे संगरेयं जनः सर्वदा स्वात्मभीनाशनाय स्मरेत् पीडितः पूर्णकृत्यो भवेत् यत् प्रसादाच्च तं सत्यनारायणं विष्णुमीशं भजे वाञ्छितं दुर्लभं यो ददाति प्रभु साधवे स्वात्मभक्ताय भक्तिप्रियः सर्वभूताश्रयं तं हि विश्वंभरं सत्यनारायणं विष्णुमीशं भजे ब्राह्मणः साधुवैश्यश्च तुङ्गध्वजो ये भवन विस्तृता यस्य भक्त्यामरा लीलया यस्य विश्वं ततं तं विभुं सत्यनारायणं विष्णुमीशं भजे येन चाब्रह्म बाल तृणं धार्यते सृज्यते पाल्यते सर्वमेतज्जगत् भक्तभावप्रियं श्रीदयासागरं सत्यनारायणं विष्णुमीशं भजे सर्वकामप्रदं सर्वदा सत्प्रियं वन्दितं देववृन्दैर्मुनीन्द्रार्चितं पुत्रपौत्रादि सर्वेष्टदं शाश्वतं सत्यनारायणं विष्णुमीशं भजे अष्टकं सत्यदेवस्य भक्त्या नरः भावयुक्तोऽस्मुदा यस्त्रिसन्ध्यं पठेत् तस्य नश्यन्ति पापानि तेनाग्निनाम् इंधनानीव शुष्काणि सर्वाणि वै श्रीचन्द्रस्तोत्र श्वेतांबरान्वितवपुर वरशुभ्रवर्णं श्वेताश्वयुक्तरथगं सुरसेविताङ्घ्रिं दोर्भ्यामृताभयगदं वरदं सुधांशुं श्रीवत्समौक्तिकधरं प्रणमामि चन्द्रम् आग्नेयभागे सरथो दशाश्वस् चात्रेयजो यामुनदेशजश्च प्रत्यङ्मुखस्थश्चतुरस्रपीठे
गदाधराङ्गो वररोहिणीशः चन्द्रं चतुर्भुजं देवं केयूरमुकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणं चन्द्रं च द्विभुजं गेयं श्वेतवस्त्रधरं विभुं श्वेतमाल्याम्बरधरं श्वेतगन्धानुलेपनं श्वेतछत्रधरं देवं सर्वाभरणभूषणम् एतत् स्तोत्रं तु पठतां सर्वसम्पत्करं शुभं शयापस्मारकुष्ठादि तापज्वरनिवारणम् इदं निशाकरस्तोत्रं यः पठेत् सततं नरः सोपद्रवाद् विमुच्येत नात्र कार्या विचारणा। अथ श्रीगुरुस्तोत्रम् शास्त्रान्तरेऽपि यत् प्रोक्तम् चरेच्छास्त्रानुसारतः महतां समयश्चापि प्रमाणं वेदसंहितम् अथ स्तोत्रं प्रवक्ष्यामि गुरोः स्वात्मस्वरूपिणः येन भक्तिपथे दिव्यः प्रसिद्ध्यते परात्मनि यः श्रीपुराणपुरुषस्य मुखारविन्दात् सम्भूतभक्तिपथमाविरभूत् प्रणेतुं साक्षात्करोति सकलां सकलात्मलीलां तं श्रीमदार्यचरणं शरणं भजेम। यस्याङ्घ्रिपङ्कजयुगेऽम्बुजवज्रचापा कौमोदकी व्रततितोरणशतपताकाः मीनाङ्कुशध्वजयवासि सरोजकुम्भास् तं श्रीमदार्यचरणं शरणं भजेम। यः शारदेन्दुधवलां विमलाब्जगर्भ वासो विशोभिततमां निजभूषणाङ्गीं स्वात्मेन्दिरात् हरिपदां दधते मृतेभ्येस्तं श्रीमदार्यचरणं शरणं भजेम। यश्चक्रशङ्खसुगदाम्बुजभूषिताङ्गो यो यज्ञसूत्रकलितो ललितोर्ध्वपाण्डुः पीताम्बरस्तुलसिकाभरणेत्युदार तं श्रीमदार्यचरणं शरणं भजेम। वर्णाश्रमश्रमकृतैर्विविधैः स्वधर्मैर्दानैर्व्रतैरपि मखैः सुतपो विरुग्रैः नाशीर्भजन्ति चरणाम्बुजमस्य हित्वा तं श्रीमदार्यचरणं शरणं भजेम। दीनस्य हीनसकलागमसाधनस्य पीनस्य पापपटलैरपि लीनबुद्धेः यस्याङ्घ्रधीनमनसः स्वयमेति भक्तिस्तं श्रीमदार्यचरणं शरणं भजेम। यः श्वाश्रितोद्धृतिकृते चकमेऽवतारान् तीर्थात्मनायुपदिदे शशुभक्तिमार्गान् सद्यः स्वयं हरिरमुस्य वशीकृतश्च तं श्रीमदार्यचरणं शरणं भजेम। निःसाधनाय चरणाम्बुजमाश्रिताय सम्यग्विशोध्य कुरुते हरिसाञ्जनाय यस्मात् परो न करुणा वरुणालयोऽन्यस्तं श्रीमदार्यचरणं शरणं भजेम।